पुरुषसूक्तम्। ॐ तच्चं व्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तनः स्वस्ते मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्यो अस्तु द्विपदे शंसदस्पदे। ॐ शान्ति शान्ति शान्तिः। ॐ सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपात् सा भूमिं विश्वतो रुत्वा अत्यतिष्ठदशाङ्गुलं पुरुष एवेदगं सर्वं यद्भूतं यच्च भव्यम् उतामृतत्वशेषान यदन्नेनातिरोहति एतावानस्य महिमा। अथो जायागं च पुरुष पादो अस्य विश्वभूतानि त्रिपादस्यामृतद्धिवि त्रिपादुद्वैतपुरुष पादो अस्य सेहाभवत् पुनः ततो विश्वव्यक्रमत सदा सशासनशने अभिः तस्माद्विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चाद्भूमिमतो पुरः यत्पुरुषेण हविषा देव यज्ञमतन्वत वसन्तो अस्य सीधाज्यं ग्रीष्म इदशरद्भिः सप्तस्यासन् परिदयः श्रीसप्तसमेतकृतः देवा यद्यज्ञं तन्वान अबध्नन् पुरुषं पशुं तं यज्ञबहिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त सादृशयश्चये तस्मादग्नात् सर्वभूतः संवृतं पृषदाज्यं पशुस्तां चक्रे वायुव्यान् अरण्यान् ग्रामाश्च ये तस्मात् सर्वभूतः तुचः सामान्यजज्ञरे छन्दागंसि जज्ञरे तस्मात् यजस्तस्मादजायत तस्मादश्व अजायन्त एके चोभयादतः गाहोः जज्ञरे तस्माज्जाता अजावयः यत्पुरुषमजधो कल्पयन् मुखं किमस्य कौ बाहू काहूरुपाद उच्येते ब्राह्मणो अस्य मुखमासीत् बाहुराजन्न कृतः ऊरु तदस्य यद्वैश्य पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जात चक्षो सूर्यो अजायत मुखान्द्रिश्चाग्निश्च प्राणद्वाहुरजायत नाभ्या असिदन्तरिक्षं शीर्ष्णोदौ समवर्तत पद्भ्यां भूमिर्दिशो श्रोत्रात् तथा लोकागम् अकल्पयन् देहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्रधीरः नामानि कृत्वा विबुधन् यदा आस्ते दाता पुरस्ताद्मुदः जहार शक्रप्रविद्वान् प्रदेशश्चसः तमेवं विद्यानामृत इव भवति नान्या पन्था अयनाय विद्यते यज्ञेन यज्ञमय।